ओम श्री सूर्यनारायणाय नमः। ध्यानम्। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते इति ध्यानम्। अथ श्री आदित्य हृदय स्तोत्रम्। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीन्वत्स समरे विजयिष्यसे। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमोत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदितिः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभिदे ऋग्यजुः-सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तमेव सृजते प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ते भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः एनमापस्सु कृच्छ्रेषु
कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसेदति राघव पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि एवमुक्त्वा ततोऽगस्त्यो जगाम स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रियतात्मवान् आदित्यं प्रेक्ष्य जप्तेदं परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमात् सर्वयत्नेन महता वृतस्तस्य वधेऽभवत् अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य ब्रवीद्रामम् अगस्त्यो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन्वत्स समरे विजयिष्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमोत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डकोऽंशुमान् हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदितिः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमोभिदे ऋग्यजुःसामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमो उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने
कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तमेव सृजते प्रभुः। पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ते भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः। एनमापस्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् नावसेदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा ततोऽगस्त्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रियतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वेदं परं हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमात्। सर्वयत्नेन महता वृतस्तस्य वधेऽभवत्। अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम्। उपगम्याब्रवीद्रामम् अगस्त्यो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनम्। येन सर्वा नरीन्वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं। जयावहं जपं नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमनम् आयुर्वर्धनमोत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं। पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः। पितरो वसवः साध्या अश्विनौ मरुतो मनुः। वायुर्वह्निः प्रजः प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुर्हिरण्यरेतादिवाकरः। हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डकोऽंशुमान्। हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः। अग्निगर्भोदितिः पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमोभेदे ऋग्यजुः सामपारगः। घनवृष्टिरपां मित्रो विन्ध्यवीथि प्लवङ्गमः। आतपे मण्डले मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते।
नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमो उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तुते। ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तमेव सृजते प्रभुः। पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ते भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः। एनमापस्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् नावसेदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्त्वा ततोऽगस्त्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघवः प्रियतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वेदं परं हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत्। सर्वयत्नेन महता वृतस्तस्य वधे भवत्। अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः। निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। श्रीवाल्मीकीये रामायणे युद्धकाण्डे अगस्त्य प्रोक्तम् आदित्यहृदयस्तोत्रम्। श्री आदित्यकवचं विनियोगः। ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि। घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं। श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं। देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं। ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे। आदित्यो लोचने पातु श्रुति पातु प्रभाकरः। घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा। जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः। स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः। अहस्करः पातु हस्तौ हृदयं पातु भानुमान्। मध्यं च पातु सप्ताश्वौ नाभिं पातु नभोमणिः। द्वादशात्मा कटिं पातु सविता पातु श्रेक्किणी। ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः। जङ्घे पातु च मार्तण्डो गलं पातु द्विषाम्पतिः।
पादौ व्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रेक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु द्विषाम्पतिः पादौ व्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा
घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रेक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु द्विषाम्पतिः पादौ व्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रेक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु द्विषाम्पतिः पादौ व्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास
प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रेक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु द्विषाम्पतिः पादौ व्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रेक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु द्विषाम्पतिः पादौ व्रध्नः सदा पातु मित्रोऽपि सकलं वपुः
वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रेक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु द्विषाम्पतिः पादौ व्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकस्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे
आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रेक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु द्विषाम्पतिः पादौ वृध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वौ नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु श्रेक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु द्विषाम्पतिः पादौ वृध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन
वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। श्रीस्कन्दपुराणे गौरीखण्डे आदित्यकवचं श्री आदित्यार्पणमस्तु। ॐ श्री सूर्यनारायणाय नमः। अथ श्री दक्षिणकाली प्रातः स्मरण स्तोत्रम्। प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणार्द्रचेत्तां प्रातर्भजामि भुजगाभरणामपर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवालकपालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य स पश्येत् कालिकापदम्। प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणार्द्रचेत्तां प्रातर्भजामि भुजगाभरणामपर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवालकपालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य स पश्येत् कालिकापदम्। प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणार्द्रचेत्तां प्रातर्भजामि भुजगाभरणामपर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवालकपालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य स पश्येत् कालिकापदम्। प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्रां उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणार्द्रचेत्तां प्रातर्भजामि भुजगाभरणामपर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवालकपालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः
तमो बुद्धिं समुत्तीर्य स पश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणार्द्रचेत्तां प्रातर्भजामि भुजगाभरणामपर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवालकपालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य स पश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणार्द्रचेत्तां प्रातर्भजामि भुजगाभरणामपर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवालकपालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य स पश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणार्द्रचेत्तां प्रातर्भजामि भुजगाभरणामपर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवालकपालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य स पश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणार्द्रचेत्तां प्रातर्भजामि भुजगाभरणामपर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवालकपालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य स पश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणार्द्रचेत्तां प्रातर्भजामि भुजगाभरणामपर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं
प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवालकपालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य स पश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणार्द्रचेत्तां प्रातर्भजामि भुजगाभरणामपर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवालकपालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य स पश्येत् कालिकापदम् प्रातः स्मरामि मदिरारुणपूर्णनेत्रां कालीं करालवदनां कमनीयमात्राम् उद्यन्नितानतगतां विगतां स्वसंस्थान् धात्रीं समस्तजगतां करुणार्द्रचेत्तां प्रातर्भजामि भुजगाभरणामपर्णां श्रीदक्षिणां ललितवाललतां सपर्णां कारुण्यपूर्णनयनां नगराजकन्यां धन्यां वराभयकरां परमार्तिहन्त्रीं प्रातर्नमामि नगराजकुलोद्भवां तां कान्तां शिवस्य करवालकपालहस्तां त्रैलोक्यपालनपरां प्रणवादिमात्रां नागेन्द्रहारकलितां ललितां त्रिनेत्रां श्लोकत्रयमिमं पुण्यं प्रातः प्रातः पठेन्नरः तमो बुद्धिं समुत्तीर्य स पश्येत् कालिकापदम् श्रीदक्षिणकाली प्रातः स्मरणस्तोत्रम् श्रीदक्षिणकालिका देव्यार्पणमस्तु।